Gurubhyo Namaha. First we will recite the 12th chapter once, because then I will start with the explanation of the whatever we have to say. द्वादशोऽध्यायः ज्ञानम्। ॐ विद्युद्दामसमप्रभां मृगपतिस्कन्दस्थितां भीषणां कन्याभिः करवालकेटविलसद्दस्ताभिरासेवितां हस्तैश्चक्रगताशिकेटविशिखां चापं गुणं तर्जनीं बिभ्राणामणलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। ॐ देव्युवाच येभिस्तवैश्च मां नित्यं स्तोष्यते यः समाहितः तस्याहं सकलां बाधां नाशयिष्याम्यसंशयम्। मधुकैटभनाशं च महिषासुरघातनं कीर्तयिष्यन्ति ये तद्वत् वधं शुम्भनिशुम्भयोः। अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतसः श्रोष्यन्ति चैव ये भक्त्या मम माहात्म्यमुत्तमम्। न तेषां दुष्कृतं किञ्चित् दुष्कृतोत्ता न चापदः भविष्यति न दारिद्र्यं नैचैवेष्टवियोजनं। शत्रुतो न भयं दस्य दस्युतो वा न च राजतः न शस्त्रानलतो यौगात् गता चेत् सम्भविष्यति। तस्मान्ममैतन्माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परं स्वस्त्ययनं हि तत्। उपसर्गानशेषांस्तु महामारी समुद्भवान् तथा त्रिविधमुत्पातं माहात्म्यं शमयेन्मम। यत्रैतत् पठ्यते सम्यक् नित्यमायतने मम सदा न तद्विष विमोक्ष्यामि सान्निध्यं तत्र मे स्थितम्। बलिप्रदाने पूजायाम् अग्निकार्ये महोत्सवे सर्वं ममैतच्चरितम् उच्चार्यं श्राव्यमेव च। जानता जानता वापि बलिपूजां तथा कृतां प्रतीचिष्याम्यहं प्रीत्या वह्निहोमं तथा कृतम्। शरत्काले महापूजा क्रियते या च वार्षिकी तस्या ममैतन्माहात्म्यं श्रुत्वा भक्तिसमन्वितः सर्वाबाधा विनिर्मुक्तो धनधान्यसुधान्वितः। मनुष्यो मत्प्रसादेन भविष्यति न संशयः। श्रुत्वा ममैतन्माहात्म्यं तदा चोत्पत्तयः शुभाः। पराक्रमं च युद्धेषु जायते निर्भयः पुमान्। रिपवः संक्षयं यान्ति कल्याणं चोपपद्यते। नन्दते च कुलं पुंसां माहात्म्यं मम शृण्वताम्। शान्तिकर्मणि सर्वत्र तथा दुःस्वप्नदर्शने गृहपीडासु चोग्रासु माहात्म्यं शृणुयान्मम। उपसर्गाशमं यान्ति ग्रहपीडाश्च दारुणाः। दुःस्वप्नं न नृभिर्दृष्टं सुस्वप्नमुपजायते। बालग्रहाभिभूतानां बालानां शान्तिकारकं सङ्गातभेदे च नृणां मैत्रीकरणमुत्तमम्। दुर्वृत्तानामशेषाणां बलहानिकरं परं रक्षो भूतपिशाचानां पठनादेव नाशनम्। सर्वं ममैतन्माहात्म्यं मम सन्निधिकारकम् पशुपुष्पार्घ्यधूपैश्च गन्धदीपैस्तथोत्तमैः विप्राणां भोजनैर्होमैः प्रोक्षणीयैरहर्निशम् अन्यैश्च विविधैर्भोगैः प्रदानैर्वत्सरेणया प्रीतिर्मे क्रियते सास्मिन् सकृत्सुचरितं श्रुतं हरति पापानि तथारोग्यं प्रयच्छति रक्षां करोति भूतेभ्यो जन्मनां कीर्तनं मम युद्धेषु चरितं यन्मे दुष्टदैत्यनिबर्हणम् तस्मिन् श्रुते वैरिकृतं भयं पुंसां न जायते युष्माभिस्तुतयो याश्च ब्रह्माशिभिः कृताः ब्रह्मणा च कृतास्तास्तु प्रयच्छन्ति शुभां मतिम् अरण्ये प्रान्तरे वापि दावाग्निपरिवारितः दस्युभिर्वावृतशून्ये गृहीतो वापि शत्रुभिः सिंहव्याघ्रानुयातो वा वने वा वनहस्तिभिः राज्ञा क्रुद्धेन चाज्ञप्तो वध्यो बन्धगतोऽपि वा आगूर्णितो वा वातेन स्थितः पोते महार्णवे पतत्सु चापि शस्त्रेषु संग्रामे वृषधारुणे सर्वाबाधासु घोरासु वेदनाप्यातितोऽपि वा स्मरन् ममैतच्चरितं नरो मुच्येत सङ्कटात् मम प्रभावात् सिंहाद्या दस्यवो वैरिणस्तथा दूरादेव पलायन्ते स्मरतश्चरितं मम। ऋषिरुवाच इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतामेव देवानां तत्रैवान्तरधीयत तेऽपि देवा निरातङ्का स्वाधिकारान् यथा पुरा यज्ञभागभुजः सर्वे चक्रोर्विनिहतारयः दैत्याश्च देव्या निहते शुम्भे देवरिपौ युधि जगद्विध्वंसिनि तस्मिन् महोग्रे तुलविक्रमे निशुम्भे च महावीर्ये शेषा पातालमाययुः। एवं भगवती देवी सा नित्यापि पुनः पुनः सम्भूय कुरुते भूप जगतः परिपालनम् तयैतन्मोह्यते विश्वं सैव विश्वं प्रसूयते सा याचिता च विज्ञानं तुष्टा रुद्धिं प्रयच्छति व्याप्तं तयैतत् सकलं ब्रह्माण्डं मनुजेश्वर। महाकाल्या महाकाले महामारी स्वरूपया सैव काले महामारी सैव सृष्टिर्भवत्यजा स्थितिं करोति भूतानां सैव काले सनातनी भवकाले नृणां सैव लक्ष्मीर्वृद्धिप्रदा गृहे सैवाभावे तथा लक्ष्मीर्विनाशायोपजायते स्तुता सम्पूजिता पुष्पैर्धूपगन्धादिभिस्तथा ददाति वित्तं पुत्रांश्च मतिं धर्मे गतिं शुभाम्। ॐ इति श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये फलस्तुतिर्नाम। द्वादशोऽध्यायः।